वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये अष्टमाह्निके द्विर्वचनेचि इति सूत्रार्थनिरूपणे पंच पक्षाः तथा योगस्यास्य प्रयोजनानि इति अंशद्वयं पाठयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति अचः परस्मिन् इति सूत्रानन्तरं द्विर्वचनेचि इति सूत्रं कृतम्। तस्य सूत्रार्थस्य निरूपणे पंचपक्षाः उपस्थापिताः। तत्र प्रथमः पक्षः अचि यः अजादेशः सः स्थानिवत् स्यात् द्वित्वे कर्तव्ये इति। अचि यः अजादेशः अजिनिमित्तकः अजादेशः स्थानिवत् भवति कदा द्वित्वे कर्तव्ये। अयं द्वितीयः अंशः। तृतीयः अंशः अजादौ प्रत्यये यः अजादेशः सः स्थानिवत् स्यात् द्वित्वे कर्तव्ये। अर्थात् अजादिप्रत्ययनिमित्तक अजादेशः स्थानिवत् भवति द्वित्वे कर्तव्ये इति। चतुर्थः अंशः द्वित्वनिमित्ते अचि यः अजादेशः सः स्थानिवत् भवति इति। पंचमः अंशः द्वित्वनिमित्ते अचि अजादेशो न भवति इति, नाम निषेधः क्रियते। षष्ठः अंशः द्वित्वनिमित्ते अचि यः अजादेशः सः द्विर्वचने कर्तव्ये स्थानिवत् भवति, नाम द्वित्वनिमित्त अजादि प्रत्ययनिमित्तकः यः अजादेशः सः स्थानिवत् भवति इति। एतेषु पंचसु पक्षेषु अयम् अन्तिमः पक्षः सिद्धान्तितः। अन्तिमः अंशः योगस्यास्य प्रयोजनानि पूर्वप्रतिषेधेन गतार्थानि भवन्ति इति कस्यचित् आक्षेपः। अन्ते स्थानिवत्व समर्थनम्। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः द्विर्वचनेचि द्विर्वचने अचि द्वित्वनिमित्ते अचि अजादेशः स्थानिवत् भवति अथवा अजादेशः न स्यात् इति द्विधा अर्थः तत्र उच्यते। एतादृश अर्थनिरूपणे अत्र पंचपक्षाः उपस्थापिताः। अचि यः अजादेशः द्वित्वे कर्तव्ये सः स्थानिवत् भवति, अयमेकः पक्षः। अत्र अचिकीर्तत् यदि अयं पक्षः स्वीक्रियेत तर्हि अचिकीर्तत् अत्र प्रक्रिया कथं? क्रूतधातुः कृतधातोः चौरादिकनिजन्तात् तिलिप्रत्ययः चङादेशः कीर्त् इ अत् नेरनिटि कीर्त् अत्। अत्र कीर्त् कथं भवति? कृत् धातोः उपधायाश्च इति सूत्रेण यत्वम् अनन्तरम् उपधायाञ्च इति सूत्रेण दीर्घः कीर्त्। इदानीं
भवता किमुक्तम् अचि यः अजादेशः सः द्विर्वचने कर्तव्ये स्थानिवत् भवति इत्युक्तम्। प्रकृते कीर्त् इत्यस्य द्वित्वे कर्तव्ये स्थानिवद्भावे कृत् इति भवति। तर्हि कृत् कीर्त् अत्, कीर्त् नाम उपधायाश्च उपधायांच, कृत् कीर्त् उपधाहर्स्वः उरत् अभ्यासकार्याणि किं रूपं स्यात् अचकीर्तत्। एतद् रूपम् इष्टं वा नेष्टम्, अचकीर्तत् इति रूपम् इष्टम्। अतः प्रथमपक्षस्वीकारे अयं दोषः वर्तते। अन्योपि दोषः वर्तते। जग्ले मग्ले अत्र अभ्यासरूपं न सिद्ध्यति इति। ग्लै धातुः तत्र स्थानिवत्वे नाम ग्लै धातोः आत्वं कृतं। यदि स्थानिवत्वं तर्हि जिग्ले एवं स्यात्। एवम् अन्यः दोषः दुद्यूषति, दिदेविशति दुद्यूषति, दिवधातोः तत्र सनि वकारस्य सनः कित्वेन वकारस्य वूट् यणादेशः द्यु। अत्र यणः यदि स्थानिवत्वं तर्हि दि द्यु, तर्हि रूपं कथं स्यात् दिद्यूषति इति अनिष्टं स्यात्। एवमेव अन्यः दोषः प्रथमपक्षे बिभवनीयषति, भवनम् आत्मनः इच्छति, भवन ल्युडन्तः, भूधातोः अवादेशः भवन। अत्र अवादेशस्य स्थानिवत्वे बुभवनीयषति इति अनिष्टं स्यात्, बिभवनीयषति इति इष्टं न स्यात् इति। तर्हि अजादौ प्रत्यये यः अजादेशः सः स्थानिवत् द्वित्वे कर्तव्ये। अयं पक्षः भवतु द्वितीयः पक्षः। एवं चेत् दुद्यूषति इत्यत्र दोषः नास्ति। कुतः? अजादिप्रत्ययनिमित्तकः अजादेशः न, अतः तत्र स्थानिवत्वं नास्ति। परन्तु अचिकीर्तत् जग्ले बिभवनीयषति तत्र स्थानिवत्वेन अभ्यासरूपं न सिद्ध्येत्। नाम पूर्वोक्ताः दोषाः दुद्यूषति एकं परिच्छेद्य अन्यत्र सर्वेपि दोषाः नाम अभ्यासरूपं न सिद्ध्यति इति दोषः। द्वित्वनिमित्ते अचि यः अजादेशः सः स्थानिवत् इति तृतीयः पक्षः भवतु। द्वित्वनिमित्ते नाम द्विर्वचने इति निमित्तम् अचि इत्यनेन अन्वेति। द्वित्वनिमित्तकः द्वित्वनिमित्तः यः अचि तस्मिन् परे यः अजादेशः सः स्थानिवत् इति तृतीयपक्षस्वीकारे क्रूच्येजन्त इति स्थले अचिकीर्तत् अनन्तरं दुद्यूषति बिभवनीयषति तत्र दोषाः वार्यन्ते। द्वित्वनिमित्तः अच् न, अतः तत्र दोषः वार्यते, स्थानिवत्वस्य प्रवृत्तिः नास्ति। जग्ले इत्यत्र येष् आदेशः द्वित्वनिमित्तः, अतः अत्र दोषः तदवस्थः। अन्यः अंशः द्वित्वनिमित्ते अचि अजादेशो न भवति, तर्हि अयं चतुर्थः पक्षः भवतु इत्युक्तौ कियत्कालपर्यन्तम् अजादेशः न भवति इति निश्चयः नास्ति इति तत्र संशयः वर्तते। अतः अयं पक्षः निर्दुष्टः न। तर्हि द्वित्वनिमित्ते अचि यः अजादेशः सः स्थानिवत् द्वित्वे कर्तव्ये इति पंचमः पक्षः। द्वित्वनिमित्त अजादिप्रत्ययनिमित्तकः अजादेशः द्वित्वे कर्तव्ये स्थानिवत् इति पंचमः पक्षः।
येषु पक्षेषु अन्तिमः पक्षः सिद्धान्तितः। अनन्तरं पूर्वविप्रतिषेधः अर्थात् अस्य योगस्य कतिचन प्रयोजनानि उक्तानि। एतानि प्रयोजनानि पूर्वविप्रतिषेधेन गतार्थानि भवन्ति किल इति काचित् शङ्का आगता। तदानीं स्थानिवद्वचनवादिनः पूर्वविप्रतिषेधवचनवादिनः उभयोः मध्ये महान् विचारः प्रवृत्तः। अन्ते सूत्रारम्भः ज्यायान् इति सिद्धान्तितः। द्विर्वचनेचि इदं सूत्रं किमर्थम् आरब्धम्? अचः परस्मिन् पूर्वविधौ इति सूत्रं वर्तते। तत् अतिदेशसूत्रं। द्विर्वचनेचि एतदपि अतिदेशसूत्रं। तर्हि अस्य सूत्रस्य का वा आवश्यकता इत्युक्तौ एकम् उदाहरणं स्वीकुर्मः। चक्रे क्रै धातोः लिटि कृ ये परत्वात् येनादेशे कृ ये। तर्हि अत्र अचः परस्मिन् पूर्वविधौ इति स्थानिवत्वस्य प्रसक्तिः नास्ति, पूर्वमात्रस्य विधौ कर्तव्ये इति। अत्र कृ इत्यस्य द्वित्वं कार्यं, परन्तु एकाचो द्वे प्रथमस्य इति एकास्त्वाभावेन द्वित्वं न भवेत् इति। अतः द्विर्वचनेचि इत्युक्तम्। अत्र पुनः कार्यातिदेशो वा रूपातिदेशो वा इति विचारः कृतः। द्विर्वचनेचि इत्यत्र अज्ग्रहणेन रूपातिदेशः ज्ञाप्यते, न तु कार्यातिदेशः इति पूर्वस्मिन् पाठ्यांशे विवृतं वर्तते। इदानीम् अस्य सूत्रस्य अर्थः कः? द्विर्वचनेचि इति सूत्रार्थनिरूपणे पञ्च पक्षाः प्रस्तुताः। के ते पञ्चपक्षाः? द्विर्वचनेचि अचि यः अजादेशः सः द्वित्वे कर्तव्ये स्थानिवद् भवति। अचि यः अजादेशः अयं प्रथमः पक्षः। द्वितीयः द्विर्वचने इत्यनेन प्रत्ययः आक्षिप्यते, अचि इति तेन अन्वेति, तदादिविधिः। अजादौ प्रत्यये परे। अजादौ प्रत्यये यः अजादेशः सः द्वित्वे कर्तव्ये स्थानिवद् भवति इति। तृतीयः पक्षः द्वित्वनिमित्ते अचि यः अजादेशः सः स्थानिवत्। प्रत्यये इत्यस्य अत्र ग्रहणं नास्ति, आक्षेपः नास्ति। द्वित्वनिमित्ते अचि, द्वित्वनिमित्तत्वं द्विर्वचने इचि इति, द्विर्वचने इति अचि इत्यस्य विशेषणं भवति। द्वित्वनिमित्ते अचि यः अजादेशः सः स्थानिवद् भवति इति। चतुर्थः पक्षः द्वित्वनिमित्ते अचि अजादेशो न भवति। पंचमः पक्षः द्वित्वनिमित्ते अचि यः अजादेशः द्वित्वनिमित्त अजिनिमित्तकः। अत्र प्रत्यये इति आक्षिप्यते। द्वित्वनिमित्त अजादि प्रत्यय निमित्तकः यः अजादेशः सः स्थानिवद् भवति। कदा? द्वित्वे कर्तव्ये। एवं रीत्या पञ्चपक्षाः तत्र प्रस्तुताः। एतेषु पक्षेषु कः पक्षः ग्राह्यः इति प्रश्नः उदेति। प्रथमपक्षः स्वीक्रियते। प्रथमपक्षः कथमस्ति? अचि यः अजादेशः, आदेशः इति पदम् अनुवर्तते स्थानिवदादेशो नल्विधौ। अचि यः अजादेशः सः स्थानिवत्, स्थानिवत् इति पदमपि अनुवर्तते। कदा? द्वित्वे कर्तव्ये। अयं प्रथमः पक्षः। अस्मिन् पक्षे दोषाः उच्यन्ते।
क्रू चेजंत दिवादि नाम धातुषु अभ्यास रूपं न सिद्ध्यति इति। क्रूत् एजंत दिवादि नाम धातु एतेषु अभ्यास रूपं न सिद्ध्यति। एकैकस्य एकैकम् उदाहरणं पश्यामः। क्रूत् धातुः चुरादि प्रकरणस्थत्वेन स्वार्थे निच् प्रत्ययः। एवञ्च क्रूत धातोः चुरादित्वात् निच् प्रत्यये लुङि प्रथमपुरुषैकवचने चिलिप्रत्यये चङादेशे क्रूत् आतु तत्र उर्रुत् इति एकं सूत्रमस्ति। ऋकारस्य ऋत्वं विधीयते विकल्पेन। अत्र ऋकारस्य ऋत्वपक्षे अचीकृतत् इति रूपं भवति। ऋत्वाभावपक्षे इदानीं विचारः। कृत्वाभावपक्षे क्रूत् धातुः क्रूत् ई नाम निच् क्रूत् ई आ चेङ् त् एवं वर्तते। कृत् उपधायाश्च यत्वम् उपधायाञ्च तेन सूत्रेण इकारस्य दीर्घः। कीर्त् एवं भवति। इदानीं भवता किमुक्तम्? अचि यः अजादेशः सः स्थानिवत्। अचि यः अजादेशः यत्वं केन सूत्रेण? उपधायाश्च यत्वं। तस्य स्थानिवत्वे क्रूत् द्वित्वं तस्य स्यात्। क्रूत् अनन्तरम् अनन्तरकृत् इत्यस्य उपधायाश्च यत्वं दीर्घः। क्रूत् कीर्त् एवं वर्तते। क्रूत् इत्यत्र अभ्यासकार्याणि ह्रस्वः उरत् कथं भवति? अचकीर्तत् इति रूपं स्यात् अनिष्टं रूपं स्यात्। अचिकीर्तत् इति रूपं न सिद्ध्येत्। एवं एजन्तस्थले अभ्यासरूपं न सिद्ध्येत्। जग्ले मग्ले ग्लै धातुः म्लै धातुः आदेश उपदेशे अशिति अनेन सूत्रेण आत्वं कृतं। ग्ला लिटस्थजयोरेशिरेच् तप्रत्ययस्य एष् आदेशः लिटि प्रथमपुरुषैकवचने ग्ला ये। इदानीम् अजादेशः भवति। अचि यः अजादेशः तस्य स्थानिवत्वे नाम ग्ला इत्यस्य स्थाने ग्लै यदि तस्य द्वित्वं ग्लै ह्रस्वः ये च इघ्रस्वादेशे इकारः स्यात् तर्हि जग्ले इति इष्टं रूपं न स्यात् जिग्ले इति अनिष्टरूपापत्तिः दोषः। अन्यः दोषः प्रथमपक्षे दिवादिषु दुद्यूषति देवितुमिच्छति सनीवन्तर्धेति सूत्रेण विकल्पेन इडागमः विधीयते। इडागमपक्षे दिदेविशति इति रूपं भवति। इडभावपक्षे कथं वर्तते? दिव् स इडागमः नास्ति। हलन्ताच्च सनः क्यत्वं दिव् स इडागमः दिव् इस। वकारस्य ऊट् ऊठे छ्वो षूडनुनासिके च वकारस्य ऊट् ततः यणादेशः द्यु द्युसाति। इडागमः नास्ति किल? इडभावपक्षे रूपमुच्यते द्युसाति एवं वर्तते। यणादेशस्य स्थानिवत्वं कुतः? यणादेशः अचि अजादेशः भवति। तस्य स्थानिवत्वे दि अभ्यासरूपं दि
तर्हि अनिष्टं रूपं किं स्यात्? दिद्यूषति इति अनिष्टं रूपं स्यात्। तथा अन्यः दोषः क्रूच्येजन्तदिवादि नामधातुषु नामधातौ भवनं ल्युडन्तन् रूपं भवनम् आत्मनः इच्छति बिभवनीयिषति। तत्र भवन भवनीय भवनम् आत्मनः इच्छति यच् भवनीय ततः सन् प्रत्ययः। अत्र द्वित्वं कार्यं, परन्तु पूर्वं भवन इत्यत्र कः धातुः? भूधातुः। गुणः भो अन अवादेशः कृतः। इदानीम् अजादेशः इत्युक्तौ अवादेशः भवति। अवादेशस्य यदि स्थानिवत्वं भू ह्रस्वे बुभवनीयिषति इति अनिष्टं रूपं स्यात् बिभवनीयिषति इति इष्टं रूपं न स्यात्। अयं दोषः। एवं रीत्या प्रथमपक्षस्वीकारे क्रूच्येजन्तदिवादि नामधातुषु यत् इष्टम् अभ्यासरूपं तत् न सिद्ध्येत्। अयं दोषः। इदानीं द्वितीयः पक्षः स्वीक्रियते। द्विर्वचने ईच्चनेन प्रत्यये इति आक्षिप्यते अचि इति तद्विशेषणं तदादिविधिः। अजादौ प्रत्यये यः अजादेशः सः द्वित्वे कर्तव्ये स्थानिवद् भवति इति। अस्मिन् पक्षे दुद्यूषति यणः अजादिप्रत्ययनिमित्तकत्वं नास्ति। अजादिप्रत्ययनिमित्तकत्वं नास्ति। कुतः? दि वकारस्य वूट् ऊठि परे यणादेशः क्रियते, तस्य प्रत्ययत्वं नास्ति। अतः यणादेशस्य अजादिप्रत्यय निमित्तकत्वाभावेन अत्र स्थानिवत्वस्य प्रसक्तिः नास्ति। एवञ्च दुद्यूषति इत्यत्र दोषः वारितः, परन्तु अचिकीर्तत् जग्ले बिभवनीयिषति अर्थात् क्रूच्येजन्त नामधातुषु दोषः तदवस्थः। कुतः? तत्र द्वित्वं क्रियते, परन्तु आदेशः अजादिप्रत्ययनिमित्तकः भवति। अतः तत्र स्थानिवत्वे अभ्यासरूपं न सिद्ध्येत्। अयं दोषः। तर्हि तृतीयः पक्षः भवतु। कः? द्वित्वनिमित्ते अचि यः अजादेशः सः स्थानिवद् भवति। अयं तृतीयः पक्षः। अस्मिन् पक्षे अचिकीर्तत् तत्र निच् बिभवनीयिषति अवादेशस्य स्थानिवत्वम् इत्युच्यते किल? तत्र ल्युट् दुद्यूषति वूट् एतेषां द्वित्वनिमित्तकत्वं नास्ति। अचिकीर्तत् निचः द्वित्वनिमित्तकत्वं नास्ति। द्वित्वनिमित्ते अचि अजादेशः बिभवनीयिषति भवन ल्युटः द्वित्व निमित्तत्वं नास्ति। ल्युट् नाम युवोरणाकौ अनादेशस्य द्वित्वनिमित्तत्वं नास्ति। दुद्यूषति ऊठः द्वित्वनिमित्तकत्वं नास्ति। अतः तत्र स्थानिवत्वस्य प्रसक्तिरिः नास्ति। दोषाः वारिताः। परन्तु एकः दोषः अवशिष्टः। कुत्र? जग्ले ग्लै धातोः लिटि प्रथमपुरुषैकवचने आदेच उपदेशे शिति अनेन सूत्रेण आत्वे ग्ला अत्र तप्रत्ययस्य एष आदेशः कृतः। एष्
लिट् लिटः तप्रत्ययः तप्रत्ययस्य एष् आदेशः द्वित्वनिमित्ते अचि यः अजादेशः द्वित्वनिमित्तत्वं एषः वर्तते लिटि धातोरनभ्यासस्य इति किल अतः स्थानिवत्वं प्रवर्तते यदि स्थानिवद्भावः तर्हि जिग्ले इति अनिष्टं रूपं स्यात् जग्ले इति इष्टं रूपं न सिद्ध्येत् अतः अयमपि पक्षः दुष्टः इति चतुर्थः पक्षः द्वित्वनिमित्ते अचि अजादेशः न भवति एतावत्पर्यन्तं स्थानिवत्वम् उक्तम् इदानीम् अजादेशः न भवति इत्युच्यते द्वित्वनिमित्ते अचि अजादेशः न भवति नाम पूर्वं द्वित्वं प्रवर्तते तदनन्तरमेव अजादेशः इति परन्तु अस्मिन् पक्षे कियन्तं कालम् असौ आदेशः न भवति इत्यत्र स्पष्टता नास्ति अजादेशः न भवति इत्युक्तं कियत्पर्यन्तम् अजादेशः न भवति समाधानं नास्ति इत्युक्तौ कश्चन समादधाति द्विर्वचने कर्तव्ये अजादेशः न भवति द्विर्वचने कृते अजादेशः भवति इति यथा कथञ्चित् तत्र समाधानमुक्तं कियन्तं कालम् इति आक्षेपस्य परिहारः तत्र कृतः वस्तुतः द्विर्वचने कर्तव्ये इति किमपि तत्र नास्ति कथम् अयम् अंशः लभ्यते इति तत्र विचारः वर्तते अतः अयमपि पक्षः नैव ग्राह्यः अन्यः पञ्चमः पक्षः वर्तते द्विर्वचनेचि द्विर्वचने इति अचि इत्यनेन अन्वेति अचि इति प्रत्यये इत्यस्य विशेषणं द्विर्वचनस्य कार्यत्वमपि विवक्ष्यते नाम एकस्य द्विर्वचनस्य अचि इत्यनेन विशेषणत्वेन अन्वयः तथा कार्यत्वम् उभयं कथम् एकेन प्रयत्नेन उभयं लभ्यते एक एव द्विर्वचनम् एकमेव वर्तते किल इत्युक्तौ तत्र स्वरूपानामेकशेष एकविभक्तौ एकशेषः एकशेषः नाम वस्तुतः तत्र एकशेष इत्यस्य एकशेष इति पदार्थः नैव विवक्ष्यते कुतः एकशेषः सह विवक्षायां प्रवर्तते द्वन्द्वापवादः एकशेषः द्वन्द्वः सह विवक्षायां प्रवर्तते अतः सह विवक्षाभावेन अत्र एकशेषः इति कथम् इत्युक्तौ एकशेषपदेन तन्त्रं लक्ष्यते नाम विभक्त्यन्ततन्त्रम् एवञ्च तन्त्रेण प्रयोगात् द्वित्वनिमित्ते अचि नाम द्वित्वनिमित्त अजादिप्रत्ययनिमित्तकः यः अजादेशः सः द्वित्वे कर्तव्ये स्थानिवद् भवति अयं पञ्चमः पक्षः अस्मिन् पक्षे दोषाः उच्यन्ते यदि द्वित्वनिमित्त अजादिप्रत्ययनिमित्तकः अजादेशः द्वित्वे कर्तव्ये स्थानिवत् इत्युच्यते तर्हि णौ स्थानिवद्भावः वक्तव्यः इति कुत्र एकवारं पश्यामः नुनावयिषति अवनुनावयिषति नु धातुः ततः निच् प्रत्ययः अचोयिणिति वृद्धिः आवादेशः नावि ततः सन् प्रत्ययः इडागमः गुणः अवादेशः नावयिष द्वित्वे ननावयिष
अत्र ननावयिषति इति अनिष्टं रूपं स्यात्। कुतः? द्वित्वनिमित्त अजादिप्रत्ययनिमित्तकत्वम्। अत्र निचः द्वित्वनिमित्तकत्वं नास्ति। तदानीम् अभ्यासे उकारश्रवणं न स्यात्। संयतः इत्वे निनावयिषति इत्यमपि अनिष्टं रूपं स्यात्। अतः नौ स्थानिवद्भावः विशेषरूपेण वक्तव्यः। एवञ्च स्थानिवत्वे नुरूपत्वं वर्तते, अतिदिश्यते। नुनावयिषति इति सिद्ध्यति। एवञ्च द्वित्व निमित्ते अचि यः अजादेशः इति पंचमपक्षे नौ स्थानिवद्भावः विशेषरूपेण वक्तव्यः इति। एवं स्थिते नौ स्थानिवद्भावस्य विशेषरूपेण कथन आवश्यकता नास्ति। नाम अपूर्वं वचनं नापेक्ष्यते। तर्हि नौ स्थानिवद्भावः कथं सिद्ध्यति इत्युक्तौ ओः पुयञ्जपरे पवर्गयञ्जग्रहणं नौ स्थानिवद्भावस्य ज्ञापकं भवति। ओः पुयञ्जि अपरे सनिपरे यदङ्गं तदवयव अभ्यासोकारस्य यत्वं विधीयते। कदा? अपर पवर्गयञ्जकारेषु परतः। अपर पवर्गयञ्जकारेषु परतः इति। अत्र पूङ् धातुः एवं पिपविशते पिपविशते पूङ् धातोः स्मिपूङ् रञ्ज्वशां सनि इडागमः। इडागमे गुणे अवादेशे किं भवति? संयतः इत्वे पिपविशते पूङ् धातुः किल। परन्तु अत्र किं भवति? द्विर्वचनेचि इति सूत्रमस्ति। पव गुणः अवादेशः कृतः। तथापि द्विर्वचनेचि इत्यनेन स्थानिवत्वं तर्हि पुकार पु इति वर्तते अभ्यासरूपं। तत्र ओः पुयञ्जपरे उकारस्य इत्वे पिपविशते इति। एवं स्मिपूङ् रञ्ज्वशां सनि पूङ् धातोः इदम् उदाहरणम्। एवं यकारस्य इयविशति इयविशति युधातोः सनि सनीवन्तर्धेति सूत्रेण इत्वे गुणे अवादेशे द्विर्वचनेचीति स्थानिवद्भावे यु यविश अस्यामवस्थायाम् अपर यकारपरत्वेन उकारस्य इत्वे इयविशति इति। एतद्वयं प्रयोजनम् ओः पुयञ्जि। इदानीं प्रश्नः क्रियते, इयविशति पिपविशते तत्र उकारस्य यत्वं सम्पादनीयं। तर्हि ओः पयपरे अवर्णपर पकार अवर्णपर यकार तावन्मात्रमेव पर्याप्तं भवति। ओः पुयञ्जपरे वर्ग प्रत्याहार जग्रहणं किमर्थम् इति प्रश्नः। वर्ग प्रत्याहार वर्ग पु इति वर्गः प्रत्याहारः यन् प्रत्याहारः जग्रहणम्। एतत् किमर्थमिति प्रश्नः। तद्यर्थं सत् नौ स्थानिवद्भावं ज्ञापयति।
विभावयिषति विभावयिषति भूधातोः निजन्तात् सन् भूयि वृद्धिः आवादेशः भावि द्वित्वे नौ स्थानिवद्भावः वर्तते इत्युक्तम् भावि स्थानिवत्वे भू इति रूपं स्यात् बुभावयिषति इति अनिष्टरूपं स्यात् अतः तत्र वोः पुयञ्ज्यपरे इति सूत्रेण उकारस्य यत्वविधानाय वोः पुयञ्ज्यपरे इति सूत्रेण उकारस्य यत्वविधानं सार्थकं भवति। अतः विभावयिषति यदि नौ स्थानिवद्भावः न स्यात् तर्हि भाव तस्यैव द्वित्वं स्यात्। भाव भाव अभ्यासकार्ये बभाव संयतः यत्वं विभावयिषति इष्टं सिद्ध्यति। अतः नौ स्थानिवद्भावस्य विभावयिषति लीलावयिषति इत्यादीनि प्रयोजनानि भवन्ति। अस्य अन्यदेकमपि प्रयोजनं वर्तते नुनावयिषति अभ्यासे उकारश्रवणं परमं प्रयोजनम्। इदानीं किमुक्तं वर्गप्रत्याहारजग्रहणं नौ स्थानिवद्भावस्य ज्ञापकम् इत्युक्तम्। यदि एवं ज्ञाप्यते तर्हि कृत् स्थले अनिष्टरूपं स्यात्। किम् इष्टं ऋत्वाभावपक्षे अचिकीर्तत् इति रूपम् इष्टम्। इदानीं नौ यदि स्थानिवत्वं स्यात् कीर्त् कुरूत् धातोः उपधायाश्च यत्वं कृतम् उपधायाञ्च अनेन सूत्रेण दीर्घः कृतः। कीर्त् नौ स्थानिवद्भावः तर्हि क्रूत् रूपम् अभ्यासरूपं स्यात्। अभ्यासस्य ह्रस्वः उरत् अचकीर्तत् इति अनिष्टं रूपं स्यात् इति शङ्का आगता। शङ्का परिह्रियते। तुल्यजातीयस्य ज्ञापकं भवति। कुतः वोः पुयञ्ज्यपरे अपरे उवर्णस्य उकारस्य यत्वं विधीयते। एवञ्च अवर्णपरत्वसम्पादकः यः आदेशः भवति तस्यैव स्थानिवत्वम्। अचिकीर्तत् अत्र अजादेशः कः यत्वं केन सूत्रेण उपधायाश्च। अत्र यत्वम् अवर्णपरत्वसम्पादकं न भवति। यत्वस्य आदेशस्य अवर्णपरत्वसम्पादकत्वं नास्ति। विभावयिषति इत्यत्र भूधातोः निजन्तात् सन् तत्र भू इत्यतः निच् प्रत्ययः कृतः। वृद्धिः आवादेशः भाव। अत्र आवादेशः भौ इ इति वर्तते किल वृद्धौ आवादेशः क्रियते। अयम् आवादेशः अवर्णपरत्वसम्पादकः। यत्र अवर्णपरत्वसम्पादकः आदेशः अजादेशः स एव स्थानिवद् भवति। तर्हि एकः दोषः अवशिष्टः। जग्ले पंचमपक्षे अर्थात द्वित्वनिमित्ते अचि यः अजादेशः द्वित्वनिमित्त अजादि प्रत्यय निमित्तकः अजादेशः स्थानिवद् भवति द्वित्वे कर्तव्ये। अस्मिन् पक्षे जग्ले इति कथम् इत्युक्तौ ये इति अजादि प्रत्ययः भवति द्वित्व निमित्तत्वं वर्तते इति प्रश्नः।
तस्य समाधानमुच्यते आदेश उपदेशे अशिति अशिति इति प्रसज्य प्रतिषेधः शिति न भवति अर्थात् आत्वस्य निमित्तत्वं नास्ति निमित्तत्वम् अनपेक्ष्य आत्वं प्रवर्तते तथा च आत्वस्य अनैमित्तिकत्वेन जग्ले इत्यत्र ग्ला इति आत्वानन्तरं स्थानिवत्वस्य प्रसक्तिः नास्ति ग्ला तस्यैव द्वित्वं जग्ले इति इष्टं सिद्ध्यति द्विर्वचने च अस्य योगस्य कानि प्रयोजनानि पपतुः पपुः पाधातोः अतुस् प्रत्यये तस् प्रत्यये अतुस् आदेशे पपतुः झिप् प्रत्यये बुस् आदेशे पपुः पपतुः पपुः इति अत्र पाधातुः आतोलोप इति च अनेन सूत्रेण आकारलोपः कृतः यदि आकारलोपः प अतुस् आलोपस्य यदि स्थानिवत्वं न स्यात् तर्हि एकास्त्वाभावेन एकाचो द्वे प्रथमस्य लिट् धातोरणभ्यासस्य द्वित्वं न भवेत् अतः पपतुः अभ्यासरूपसिद्धिः आलोपस्य स्थानिवत्वेन एकास्त्वात् द्वित्वं सिद्ध्यति जग्मतुः जग्मुः जग्मतुः गमधातोः लिट् प्रथमपुरुष द्विवचनम् उपधालोपः गम अनच्कत्वेन द्वित्वं न प्राप्नोति स्थानिवत्वेन साच्कत्वात् द्वित्वं सिद्ध्यति अन्यत् प्रयोजनम् आटिटत् आशिषत् अटधातोः ण्यन्तात् लुङ् आडागमः आटश्च वृद्धिः आट् इ आत् एवं स्थिते नेः लोपः आट् इदानीं द्वित्वं कार्यम् अजादेर्द्वितीयस्य द्वितीयाच् नास्ति द्वितीयाज्रहितत्वेन अत्र टिशब्दस्य द्वित्वं न स्यात् यदि स्थानिवत्वाभावे दोषः चक्रतुः चक्रुः चक्रतुः क्रीधातोः लिट् प्रथमपुरुष द्विवचनं कृ अतुस् यनादेशः कृतः कृ इति वर्तते अनिष्कत्वात् द्वित्वं न स्यात् अतः स्थानिवत्वं स्थानिवत्वे साच्कत्वेन द्वित्वे चक्रतुः इति रूपं सिद्ध्यति कश्चन एतानि प्रयोजनानि निरस्यति किञ्चित् अपूर्वं वचनं करोति कथं यण् अय् अव् आय् आव् आल्लोप उपधालोप निलोप उत्व एतानि उत्वानि एतेभ्यः पूर्वविप्रतिषेधेन द्विर्वचनं भवति अपूर्वतया वचनं क्रियते यणपेक्षया अयादेशापेक्षया अवादेशापेक्षया एवं निलोपापेक्षया उत्वापेक्षया पूर्वविप्रतिषेधेन द्वित्वं प्रवर्तते एवञ्च आदावेव द्वित्वम् अतः द्विर्वचने च इति स्थानिवत्वस्य पपतुः इत्यादीनि प्रयोजनानि भवितुं नार्हन्ति इति विप्रतिषेधे परं परशब्दः इष्टवाचि अतः पूर्वविप्रतिषेधः तत्र आदृतः स्वीकृतः एवञ्च पूर्वविप्रतिषेधेन द्वित्वं प्रवर्तते अनेनैव निर्वाहात् अयम् आरम्भः मास्तु इति एतत् सन्दर्भे सूत्रारम्भ पूर्वविप्रतिषेधवादिनोः मध्ये महान् कोलाहलः प्रवृत्तः सूत्रारम्भवादी
पपतुः इत्यादीनि प्रयोजनानि प्रदर्शयति। प्रत्याख्यानवादी पूर्वविप्रतिषेधवचनेन तानि प्रयोजनानि निराचष्टे। इदानीं सूत्रारंभवादी कथयति यदि इदं सूत्रं न स्यात् चुक्षावयिषति क्षुधातोः निचि सने चक्षावयिषति तत्र उत्वसंपादनाय ओदौदादेशस्य उद्भवति चुटुतुशरादेः इति अपूर्वतया वक्तव्यं पूर्वविप्रतिषेधवादिना। स्थानिवद्भावात् क्षुरूपं वर्तते, अतः योगारंभपक्षे वचनस्य आवश्यकता नास्ति। अतः मत्पक्षे लाघवं वर्तते इति आरंभवादी कथयति। तदानीं पूर्वविप्रतिषेधवादी सः सूत्रारंभवादिनः मतेपि गौरवं प्रदर्शयति। नौ स्थानिवद्भावः ज्ञापनीयः, तदर्थं वोः पुयञ्जि इति वक्तव्यं। तदानीमेव वर्गप्रत्याहारजग्रहणं ज्ञापकं भवति। अतः भवन्मते अपूर्वतया वोः पुयञ्जि इति वक्तव्यम्। उत्ववादिना एतत् न वक्तव्यं। कुतः? संयतः इति सूत्रेणैव यत्वं सिद्ध्यति इति। तदानीं सूत्रवादी स्वमते लाघवं प्रदर्शयति। संयतः इति सूत्रं वर्तते, इतः इति उत्तरत्र अनुवर्तते, परार्थं भविष्यति। वोः पुयञ्जि इति सूत्रेण यत्वं विधीयते, अतः एतत् अपूर्वं न, परन्तु भवता अपूर्वतया चुक्षावयिषति इत्यादौ उत्ववचनं कर्तव्यम्। अतः भवन्मते गौरवं वर्तते इत्युक्तौ उत्ववादी कथयति ममापि उत्तरार्धं भविष्यति। यथा संयतः भवता प्रस्तुतः एवं उत्परस्यातः अतः उद्भवति इत्युक्तम्। उत् इति उत्तरसूत्रे तत्रापि अनुवर्तते, अतः उद्वचनं मन्मते अपूर्वं न भवति इति। तदानीं सूत्रवादी कथयति भवता वोः पुयञ्जि इति सूत्रम् अवश्यं वक्तव्यम्। किमर्थम्? उत्प्यपविशते पूर्वविप्रतिषेधवादिना अवश्यं वोः पुयञ्जि इति सूत्रं वक्तव्यम्। किमर्थं वक्तव्यम्? उत्प्यपविशते पूङ् धातोः सन् यत्वं नाम इडागमः स्मिपूङ्रञ्जिवशांसनि इति सूत्रेण इडागमः। पू इस तत्र द्वित्वात् पूर्वं परत्वात् गुणः भवति। पो इस इदानीम् अवादेशः प्रवर्तते, द्वित्वं प्रवर्तते। भवता किमुक्तम्? अवादेशादिभ्यः पूर्वं पूर्वविप्रतिषेधेन द्विर्वचनं प्रवर्तते इति किल। अतः पो इत्यस्य द्वित्वं। यदि पो इत्यस्य द्वित्वं तर्हि ह्रस्वे पुपविशते, तर्हि उकारस्य यत्वं केन सूत्रेण भवति? वोः पुयञ्ज्यपरे। अतः पूर्वविप्रतिषेधवादिनापि अवश्यं वोः पुयञ्ज्यपरे इति वक्तव्यम्। अतः मन्मते गौरवं किमपि नास्ति। तस्मात् पूर्वविप्रतिषेधापेक्षया द्विर्वचनेचि इति स्थानिवद्वचनमेव ज्यायः इति सिद्धान्तः कृतः। समाप्तम्।